बोधे यह अर्थः चर्मः भवति सः अर्थः अत्र ध्यानं ददातु बोधे यः अर्थः चर्मः भवति सः अर्थः मुख्य विशेष्यः तर्हि घटो नास्ति इत्यस्मात् वाक्यादयति घट कर्तृक सत्ता भावः अयम् अर्थः बुध्यते चेत् कस्य मुख्य विशेष्यतया आभानम् अभाव वदा उच्चैः वदा अभावस्य मुख्य विशेष्यतया भानम् उच्चैः वद भानम् भवति किन्तु वैयाकरणानां सिद्धान्तः वर्तते व्यापारस्य मुख्य विशेष्यतया भानम् यदि व्यापारस्य मुख्य विशेष्यतया भानम् करणीयं चेत् किं करणीयम् अन्ते व्यापारः स्थापनीयः अन्ते कः स्थापनीयः व्यापार तर्हि अभाव प्रतियोगिक घट कर्तृक सत्तानुकूल व्यापारः इदानीम् अन्ते कः अस्ति व्यापार अतः व्यापार मुख्य विशेष्यकः शब्दबोधः उपपद्यते एवं खलु पदार्थयोर्भेदः न भवति खलु घटक प्रतियोगिका अभावः अभाव प्रतियोगी घटः इति पदार्थयोर्भेदः वर्तते किन्तु प्रकार विशेष्य भावयोः भेदः अस्ति किन्तु वैयाकरणानां सिद्धान्तः उपपद्यते अवगतं तर्हि निषेधपक्षे इदं गौरवं भवति विधिपक्षे तु लाघवं वर्तते नयर्थ नयः अध्याहारः न करणीयः तस्य क्रियायाम् अन्वयः विशेष्यतया न स्वीकरणीयः तस्य यदि अभावमुख्यविशेष्यशाब्दबोधोपपादनार्थम् अन्वयः क्रियते चेत् प्रकारतया अन्वयः करणीयः एतत् सर्वं न स्वीकरणीयं प्रकारतया अन्वयः क्रियते चेत् एकः अतिरिक्तः कार्यकारणभावः स्वीकरणीयः नयर्थप्रकारकशाब्दबोधं प्रति धातुजन्योपस्थितिः कारणम् एतत् सर्वं निषेधपक्षे स्वीकरणीयं भवति विधिपक्षे तु न स्वीकरणीयं तस्मात् विधिपक्षे लाघवं वर्तते अतः लाघवात् विधिपक्ष एव उचितः इति कृत्वा भट्टोजिदीक्षितेन सिद्धान्तकौमुद्याम् आमि परतः नदीसंज्ञा विकल्पेन भवति इति विधिमुखेन सूत्रार्थः उपवर्णितः एवं खलु कुत्र यदि नयः अध्यहारः न क्रियते चेत् अभावस्य उपस्थितिः केन पदेन स्यात् बा इत्यनेन कस्य इदानीं तदेव बा इत्यस्य अर्थः वर्तते विकल्पः विकल्पपदार्थतया एव निषेधपदार्थोऽपि प्रविष्टः यतोहि न वेति विभाषा निषेधविकल्पयोः बा विभाषा संज्ञा वर्तते तर्हि बा पदार्थे एव निषेधपदार्थः प्रविष्टः वर्तते तदर्थं पृथक्तया नयः अध्याहारः न करणीयः तर्हि इदानीं बा शब्दस्य अर्थः निषेधविकल्पः एवञ्च यः बा शब्दस्य तत्र शक्तिः एवञ्च यः अर्थः सिद्धः तम् अर्थं परित्यज्य अपूर्वम् अर्थम् उपस्थापयति विभाषाशब्दः वा शब्दः अत्र निषेधः नेयङ् वङ् स्थानावस्त्री इति सूत्रेण सिद्धः अतः केवलं विधिपक्ष एव वा इत्यनेन उपस्थाप्यते न तु निषेधपक्षः एवं खलु वा इत्यनेन इत्युक्ते विकल्पेन विधानमस्ति खलु तर्हि विधि कस्य भवति यस्य पूर्वतः प्राप्तिः न वर्तते तस्य विधित्वम् अपूर्वबोधकत्वं विधित्वं तर्हि अपूर्वबोधकत्वं कुत्र अस्ति विधाने इत्युक्ते निषेधाभावे अपूर्वबोधकत्वं निषेधस्तु पूर्वतः नेयङ् वङ् स्थानावस्त्री इति सूत्रेण निषेधः बोधितः विधिपक्षः केनापि बोधितो न वर्तते अतः विधिपक्षे एव अपूर्वबोधकत्वरूप विधेयत्वं स्वीक्रियते सर्वत्र विभाषास्थले विकल्पस्थले इयमेव स्थितिः अत एव क्वचित् व्यवस्थितविभाषा क्वचित् प्राप्तविभाषा क्वचित् अप्राप्तविभाषा इति स्वीक्रियते खलु विभाषा त्रिविधा
प्राप्त विभाषा, अप्राप्त विभाषा, प्राप्ता प्राप्त विभाषा, सायव विभाषा, उभयत्र विभाषा इति कथ्यते। एवं खलु? तरी प्राप्ता प्राप्ति इत्युक्ते किञ्चिदंशे प्राप्ति ही, किञ्चिदंशे अप्राप्ति ही इति प्राप्ता प्राप्त विभाषा। तस्य उदाहरणं स्मर्यते, अत्र आगतं स्यात्। प्रथम चरम तयाल पार्थ कतिपय नियमाश्च इति सूत्रं वर्तते। हाँ, माम पृच्छन्तु किम किम। हाँ, वासरूपो स्त्रियाम, एवं एवं वर्तते। वासरूप स्त्रियाम इति परिभाषा सूत्रम अस्ति। किम किम? कारक प्रकरणे हिरिक्रोरण्यतरस्याम इत्यपि सूत्रं वर्तते, किन्तु इदानीं भवतां सर्वेषां तस्य सूत्रस्य अध्ययनं न जातं खलु, अतः तत् सूत्रं परित्यज्य यत् सूत्रं भवद्भिः अधीतं वर्तते तत् सूत्रं वदामि, तत्रापि वक्ष्यामि। इदानीं नियमशब्दस्य पूर्वतः सर्वनाम संज्ञायाः सर्वादिगणे पाठात् सर्वादीनि सर्वनामानि इति सूत्रेण प्राप्तिः, इतरेषाम् अप्राप्तिः वर्तते खलु, तरी किंचिदंशे प्राप्ति ही, किंचिदंशे अप्राप्ति ही, अतः प्रथम चरम तयाल्पार्थ कतिपय नियमाश्च इति सूत्रे विभाषा जसी इत्यस्मात् सूत्रात् या विभाषा वर्तते सा प्राप्ता प्राप्त विभाषा। एवमेव ह्रीक्रोरण्यतरस्याम् इत्यत्रापि यदा क्रीधातुः विकारार्थकः वर्तते, क्रीधातुः विकारार्थकः, तदा अड्यन्तस्य अड्यन्त प्रकृतेः क्रीधातोः अकर्मकत्वात् अकर्मकधातोः अड्यन्तावस्थायाः कर्तुः अड्यन्तावस्थायां कर्मसंज्ञा गतिबुद्धि प्रत्यवशानार्थशब्दकर्म कर्मकाणाम् अणिकर्तासणौ इति सूत्रेण कर्मसंज्ञा प्राप्ता वर्तते। यदा क्रीधातुः न विकारार्थकः, विकारार्थकः क्रीधातुः अस्ति न वा, न ज्ञायते। वायुः विकुरुते, वायुः विकुरुते, सैन्धवाः विकुर्वते इति अस्ति अकर्मकाच्च इति सूत्रेण आत्मनेपदमस्ति खलु, कदा यदा विकारार्थकः क्रीधातुः भवति तदा आत्मनेपदं, वायुः विकुरुते, वायुः विकारं आपद्यते इत्यर्थः। तर्हि यदा विकारार्थकः क्रीधातुः भवति तदा अकर्मकाच्च इति सूत्रेण आत्मनेपदं विकुरुते, तर्हि क्रीधातुः अकर्मकः अस्ति न वा। यदा क्रीधातुः अकर्मकत्वेन अङ्गीक्रियते तदा अकर्मकधातोः अड्यन्तावस्थायाः कर्तुः अड्यन्तावस्थायां कर्मसंज्ञा गतिबुद्धि इति सूत्रेणैव प्राप्ता वर्तते। यदा क्रीधातुः उत्पत्त्यर्थकः अस्ति, घटं करोति इत्यादि स्थले उत्पत्त्यर्थकः क्रीधातुः प्रसिद्ध एव, अतः एतादृशस्थले गतिबुद्धि प्रत्यवशानार्थशब्दकर्मा कर्मकाणाम् अणिकर्तासणौ इति सूत्र घटक गत्यादि शब्दांतर्गतत्वेन उत्पत्त्यर्थकस्य क्रीधातोः अंतर्भावः न जातः, अतः तदा गतिबुद्धि इति सूत्रेण कर्मसंज्ञायाः प्राप्तिः न वर्तते। अतः एकस्मिन् अर्थे प्राप्तिः, अपरस्मिन् अर्थे अप्राप्तिः इति कृत्वा हिरिक्रोरण्यतरस्याम् इति सूत्रेण विधीयमाना या कर्मसंज्ञा सा प्राप्ता प्राप्त विभाषया विधीयते, अर्थात् उभयत्र विभाषया। एवं खलु? चलन्तु, इदं प्रसंगांतरम् आसीत्, अतः किञ्चित् वेगेन उक्तवान्, अन्यथा मूलपाठस्य समाप्तिः न भवति खलु। वदन्तु। एवमेव इति ह्रस्वश्च, अत्र यथा विधिपक्ष एव अङ्गीकृतः तदवत् इति ह्रस्वश्च इति सूत्रेऽपि विधिपक्ष एव लाघवात् अङ्गीकरणीयः, अर्थात् ह्रस्व इकारोकारयोः नित्यस्त्रीलिङ्गवाचिनोः नितिप्रत्यये परतः विकल्पेन नदीसंज्ञा भवति, अयमेव विधिमुखेन सूत्रार्थः अङ्गीकरणीयः। तत्र सिद्धान्तकौमुद्यां हापितः क्वासि हेसु भ्रूः इति अस्ति भट्टिप्रयोगः, हापितः क्वापि
हे सुभ्रुः इति अस्ति सिद्धान्तकौमुद्या। रामस्य भट्टिकाव्ये अयं प्रयोगः कृतो वर्तते। अत्र भगवतः रामस्य इदं उदाहरणमस्ति। हापितः त्याजितः असि हे सुभ्रुः। अत्र सीताम् उद्दिश्य सीता विहरिणः रामस्य इदं वचनं वर्तते। हापितः, हापितः इत्युक्ते वहात्यागे। हापितः हापितः इत्यस्य अर्थः त्याजितः। तर्हि त्याजितः असि हे सुभ्रुः। सुभ्रुः इत्युक्ते सीते। अत्र सुभ्रुः इति सीता इत्यनेन साकं सामानाधिकरण्यात् सुभ्रुः इत्यत्र का विभक्तिः? संबोधन विभक्तिः। एवं खलु, संबोधन विभक्तौ सुभ्रू शब्दस्य अम्बार्थ नद्योर ह्रस्वः इति सूत्रेण ह्रस्वो वक्तव्यः। ह्रस्वः आदेशः नदी संज्ञा प्रयुक्त एव वक्तव्यः। नदी संज्ञा तु सुभ्रु शब्दावयव उकारस्य न भवितुम् अर्हति। यतो हि सुभ्रु शब्दे कस्मिश्चिदपि प्रयोगे अर्थात विभक्तित्वावच्छेदेन एकविंशति विभक्तिषु मध्ये वन्निष्ठ आधेयता निरूपिताधिकरणताश्रयत्वेन सुभ्रु शब्दावयव भकारुत्तरवर्ती उकारः न दृष्टः। दृष्टः न दृष्टः। अतः यत्र यंग वंगौ निष्पद्येते तत्रैव अयम् निषेधः। एवं खलु, यत्र यंग वंगौ न भवतः अर्थात अपवादत्वेन बाधितः तत्र अयम् न निषेधः। एवं खलु, तर्हि अत्र शुभ्रु हापितः क्वासि हे, अहं शुद्धं वाक्यं वदामि खलु, इदमेव अस्ति। यदि मध्ये इतस्ततः किञ्चित् भवति चेत् नूनं ज्ञापयन्तु। तर्हि हापितः असि, हापितः क्वासि हे सुभ्रुः। अत्र भ्रू शब्दस्य नदीसंज्ञायाः निषेधः वक्तुं न शक्यते। नदीसंज्ञाया नदीसंज्ञा वक्तुं न शक्यते चेत् अम्बार्थ नद्योर ह्रस्व इति सूत्रेण कथं ह्रस्वादेशः? तदा वदामि, तदा भट्टोजी दीक्षितस्य अत्र समाधानम् अयं प्रयोगः ह्रस्वानुपपत्या ह्रस्वरूपः प्रयोगः, ह्रस्वघटितः प्रयोगः प्रामादिकः। अन्ये आचार्याः अत्र समाधानं कर्तुं प्रयासं अकार्षुः, तेषां प्रयासः सम्यक् न वर्तते इत्यपि प्रौढमनोरमा ग्रन्थे भट्टोजी दीक्षिताः प्रतिपादयिष्यन्ति। किं किम् अवगतम्? हापितः क्वासि हे शुभ्रुः अत्र ह्रस्वेन न भाव्यम्, नदीसंज्ञायाः अभावात्। तर्हि ह्रस्वादेशः कथं कृतः? तर्हि ह्रस्वादेशः प्रामादिक एव इति कस्य मतम्? भट्टोजी दीक्षितानां मतम्। अन्ये आचार्याः अत्र ह्रस्वादेशं साधयितुं नानायत्नानि कृतवन्तः सन्ति। तेषाम् उपायः यत्नविशेषरूपः अत्र न सङ्घटते, न उचितः इत्यपि भट्टोजी दीक्षिताः प्रतिपादयिष्यन्ति इति द्वयम्। आदौ कथं न नदीसंज्ञा भवति इति, आक्षेपः वङ् स्थानित्वेन वङ् निष्ठ आधेयता निरूपिताधिकरणताश्रयत्वस्य अभावेन नदीसंज्ञायाः अभावः। नदीसंज्ञा न वर्तते, नदीसंज्ञा नास्ति चेत् नदित्वप्रयुक्तः अम्बार्थनद्योर् ह्रस्वः इति सूत्रेण ह्रस्वः अनुपपन्नः, ह्रस्वादेशः न प्राप्तः। तर्हि हे सुभ्रुः इत्यत्र ह्रस्वादेशः कथं कृतः इति चेत् अत्र केचित् इत्युक्ते अत्र ह्रस्वादेशविधानार्थं
केचित् वदन्ति किं वदन्ति वामि इत्यस्मात् सूत्रात् वा इति इह अपकृष्यते वामि इति सूत्रात् वा इति अपकृष्यते पुत्र ने यंग वंग स्थानावस्त्री इति सूत्रे वा इति अपकृष्यते एवञ्च विकल्पेन नदी संज्ञायाः अभा निषेधः खलु तर्हि विकल्पेन नदी संज्ञायाः निषेधश्चेत् वा इति इत्यस्य अर्थः विभाषा विकल्पः तर्हि व्यवस्थित विभाषा श्रेणेन व्यवस्थित विभाषा इत्युक्ते क्वचित् क्वचित् प्रवृत्ति क्वचिद प्रवृत्ति तर्हि ने यंग वंग स्थाना वस्त्री इति सूत्रेण निषेधस्य क्वचित् प्रवृत्तिर् भविष्यति क्वचित् प्रवृत्तिर् न भविष्यति वा इत्यत्र व्यवस्थित विभाषा श्रेणात् तर्हि अत्र वा इत्यस्य अनुवृत्ति अपकर्षणं क्रियते तत्र व्यवस्थित विभाषा श्रेणेन भ्रू इत्यस्य नदी संज्ञायाः निषेधः न भविष्यति अतः ह्रस्वादेशः त्यज्यति इति केचित्तुकाराणां मतं तत् न सम्यक् यतोहि वा इत्यस्य अनुवृत्ति स्वीकारे ने यंग वंग स्थानावस्त्री इति सूत्रे नयोपादानं व्यर्थं स्यात् यतोहि नयोपादानं किमर्थं नदी संज्ञायाः निषेध बोधनार्थं वा इति विकल्पार्थकस्य वा शब्दस्य अनुवृत्तिः क्रियते तर्हि विकल्पेन नदी संज्ञा भवति खलु तर्हि नदी संज्ञायाः अभावपक्षे कः सिद्धः निषेधः सिद्ध एव यदा विकल्पेन नदी संज्ञा भवति इत्युच्यमाने एकदा नदी संज्ञा भवति एकदा नदी संज्ञा न भवति तर्हि नदी संज्ञा न भवति इत्युक्ते नदी संज्ञायाः निषेधः सिद्धो न वा तदर्थं नयः प्रयोगः न करणीयः नेयं वङ् स्थानावस्त्री इति सूत्रे तस्मात् अत्र वा इत्यस्य अनुवर्तनं कर्तुं न शक्य अपकर्षणं कर्तुं न शक्यते इदमेकं व्यवस्थित विभाषा श्रीयते इत्यत्र किं प्रमाणं यदि व्यवस्थित विभाषा श्रीयेत तथा सति वामि इत्यत्र आमि परतः अपि नदी संज्ञायाः व्यवस्थित विभाषया क्वचित् निषेधः न भवति इति वक्तव्यं खलु अर्थात् निषेध निषेधे विधि विकल्पः इति चेत् क्वचित् नदी संज्ञा न भवति इति वक्तव्यं तादृशस्थलं कुत्र अस्ति अतः वा शब्दस्य इह अपकर्षणं कृत्वा व्यवस्थित विभाषाम् आश्रित्य हापितः क्वासि हे सुभ्रुः इत्यत्र हरस्वादेशस्य साधुत्वम् उपपादयितुं न शक्यते इति केचित्तुकाराणाम् आशयम् उपवर्ण्य भट्टोजिदीक्षितैः खण्डनं कृतम् केचन भवतां प्रश्नः न अवगतः मया एवं नदीसंज्ञार्थं न नदीसंज्ञा यदा भविष्यति तदा एव नदीत्वप्रयुक्तः ह्रस्वादेशः एवं खलु तर्हि सुभ्रू इत्यस्य भ्रू सुभ्रू इत्यस्य नदीसंज्ञा न वर्तते नदीसंज्ञा नास्ति चेत् नदीत्वप्रयुक्त ह्रस्वादेशः न भविष्यति इदं पूर्वं सम्प्रधार्यता तदनन्तरम् अत्र ह्रस्वादेशः यः कृतो वर्तते स प्रामादिकः इति भट्टोजिदीक्षितस्य मतम् सुभ्रू इत्यत्र ह्रस्वादेशेन न भाव्यम् अवगतम् ह्रस्वादेशः कृतो वर्तते स ह्रस्वादेशः प्रामादिकः इति कस्य मतम् भट्टोजिदीक्षितस्य मतम् इदं पूर्वं मनसि स्थापनीयम् तदनन्तरम् अत्र ह्रस्वादेशस्य साधुत्वार्थं केचित्तुकाराः आगताः केचित्तुकाराः इत्युक्ते केचित् केचित्तुकाराः ते वदन्ति ने यंग वंग स्थानावस्त्री इति सूत्रे वामि इत्यस्मात् सूत्रात् वा ग्रहणम् अपकृष्यते तर्हि विकल्पेन नदी संज्ञायाः निषेधः क्रियते
तरी विकल्पेन निषेध इत्युक्ते एकस्मिन् पक्षे नदी संज्ञा भविष्यति। अवगतवान्? तरी इदानीं सुभ्रु शब्दस्य निषेधा भाव पक्षे नदी संज्ञा भविष्यति न वा? तरी नदी संज्ञा प्रयुक्त ह्रस्वादेशः अम्बार्थ नद्योर ह्रस्व इति सूत्रेण भविष्यति। अतएव भट्टि महाकाव्ये हापितः क्वासि हे सुभ्रु इत्यत्र ह्रस्वादेशः कृतो वर्तते। अवगतवान्? अतः क्रमेण यदि कालः न्यूनः वर्तते मया पाठ्यक्रमः समापनीयः अस्ति। वदन्तु। तन्मन्दं तन् न उचितम्। एवम् अत्र नेयङ्वङ् स्थानावस्त्रीति सूत्रे वामि इत्यस्मात् सूत्रात् वाग्रहणम् अपकृष्यते, एवञ्च नेयङ्वङ् स्थानावस्त्रीति सूत्रेण विकल्पेन नदीसंज्ञायाः निषेधः बोध्यते, तथा सति नयग्रहणस्य वैयर्थ्यापत्तिः वामि इति सूत्रस्य वैयर्थ्यापत्तिश्च। वामि इति सूत्रं किमर्थम् आरब्धम्? आमि परतः विकल्पेन नदीसंज्ञा भवति एतदर्थम्। इदानीं यदि सर्वासु विभक्तिषु नदी संज्ञा निषेधः विकल्प्यते चेत् आम विभक्तौ निषेधा भाव पक्षे नदी संज्ञा सिद्धा अस्ति एव, तर्हि वामि इति सूत्रस्य वैयर्थ्यम्। इदमेकम्। द्वितीयं, वा पदार्थ तया एव निषेध पदार्थः प्रविष्टः खलु। वा इत्युक्ते न वेति विभाषा, निषेध विकल्पयोः विभाषा संज्ञा। तर्हि वा इत्युक्ते विभाषा, विभाषा पदार्थ घटकतया एव निषेध पदार्थः प्रविष्टः वर्तते, अतः निषेध पदार्थमेव बोधयितुं सूत्रे नयः प्रयोगः अनावश्यकः। तस्मात् अत्र सूत्रे नेयङ्वङ् स्थानावस्त्रीति सूत्रे नयग्रहणस्य वैयर्थ्यापत्ति, वामि इति सूत्रस्य च वैयर्थ्यापत्ति स्यात्, तस्मात् एवं व्याख्यानं कर्तुं न शक्यते। अन्ये तु इदानीं तस्मात् ह्रस्वादेशः प्रामादिकः इति दीक्षित मतं सिद्धम्। अन्ये तु अत्र सामान्येन पुंसकम्, अत्र कश्चन विशेष्य पदार्थः न विवक्षितः अपि तु सामान्यं वर्तते, तर्हि सामान्येन पुंसकमस्ति, अतः अत्र अम्बार्थ नद्योर् ह्रस्व इति सूत्रेण न ह्रस्वः, ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वादेशः वर्तते इति अन्ये समादधुः, तदपि समाधानं न युक्तं, यतोहि सीता विहरिणोः रामस्य इदं वचनं वर्तते। सीता विहरिणः रामस्य इदं वचनं वर्तते, तर्हि सुभ्रु इति पदेन कस्य विशेष्यतया अवगमो भवति? सीताया एव प्राधान्यमस्ति खलु, अतः नपुंसकत्वम् अत्र विवक्षयितुं न शक्यते, अपि तु स्त्रीत्वमेव विवक्षितं वर्तते। सीता विहरिणो रामस्य वाक्ये सीताया एव प्राधान्यतया विशेष्यतया सुभ्रु इति विशेषणं सीताया एव स्यात्, अतः नपुंसकत्वस्य विवक्षाभावेन ह्रस्वो नपुंसके प्रातिपदिकस्य इति सूत्रेणापि अत्र ह्रस्वादेशः भवितुं न अर्हति, तस्मात् ह्रस्वघटितः प्रयोगः प्रामादिक एव। प्रयोगस्य तथा प्रयोगकरणस्य किं स्वारस्यम् अस्ति इति अन्ते अहं वक्ष्यामि। तथा प्रयोगः भट्टी काव्ये किमर्थं कृतः? इदानीं साधु प्रयोग न, इदानीं काव्ये काव्यशास्त्रे प्रयोगस्य न वैशिष्ट्यम् अपि तु गुणालङ्कारयोरेव वैशिष्ट्यम्। प्रयोगस्य न वैशिष्ट्यम् अपि तु गुणालङ्कारयोरेव वैशिष्ट्यम्।
काव्यस्य आत्मा ध्वनिः अस्ति खलु तर्हि ध्वनिः इत्युक्ते व्यंग्यार्थः काव्यस्य आत्मा वर्तते चलति खलु चलतु चिंता नास्ति अत्र सुभ्रुः इत्यत्र ह्रस्वादेशः अब न शुद्धः इत्युक्ते प्रामादिकः यदि तथा वैयाकरणः वर्तते दंडीभट्टः स जानाति यत् अयं प्रयोगः असाधु तथापि अपशब्दं प्रयुङ्क्ते तर्हि अपशब्दस्य बोधकता वाचकता अर्थबोधकता च प्रसिद्धा वर्तते अर्थबोधस्तु भवति तथापि स जानन् अस्ति सुभ्रु इत्यत्र ह्रस्वादेशः भवितुं नार्हति तथापि ह्रस्वादेशं कुर्वतः दण्डिभट्टस्य कः अभिप्रायः कः आशयः तर्हि ह्रस्वादेशेन इदं ज्ञायते यत् विरहकाले स यदि दुःखितः भवति विरही भवति यदि आपत्तौ पतितः भवति तदा शब्दप्रयोगस्य शुद्धत्वाशुद्धत्वविचारं न कुरुते तादृशः पुरुषः अतः इदानीं कीदृशस्य रामस्य इदं वचनं वर्तते सीता विरह विशिष्टस्य रामस्य सामान्य विरहः नास्ति सीतया साकं यदा वियोगः जातः तदा सा सामान्य वियोगः न वर्तते श्रीधराचार्यः कथयति अहं वेद्मि अहं वेद्मि शुको वेत्ति वेत्ति राजा पुरुर्वा भार्या वियोगजं दुःखं किञ्चित् वेत्ति राघवः प्रिया वियोगजं दुःखं किञ्चित् वेत्ति राघवः अयं यः रामचन्द्रः वर्तते स तु किञ्चित् वेत्ति अस्य राजा पुरुर्वा यदा उर्वश्याः वियोगः जातः तदा स इतोपि अधिकं दुःखम् अनुभूतवान् अस्ति अयं राघवस्तु भार्या वियोगजं दुःखं किञ्चित् व्यत्ति तर्हि यदि किञ्चित् दुःख वेदनापन्नस्य कर्तुः एतादृशी स्थितिः वर्तते चेत् यदि महद्दुःखं स्यात् तर्हि कीदृशी स्थितिः भवेत् इति अर्थं ध्वनयितुम् अत्र अपशब्दप्रयोगः कृतो वर्तते तेन काव्यस्य अत्र महत्त्वं गुणस्य वर्धनं भवति यदि हापितः क्वासि हे शुभ्रू इति स्यात् तथा सति अत्र काव्यस्य गुणस्य महत्त्वं नश्येत न तु महत्त्वस्य वृद्धिः स्यात् एतदर्थम् अत्र अपशब्दप्रयोगः भट्टिग्रन्थे कृतो वर्तते एवं खलु इति भैरवमिश्राः एवं प्रतिपादयन्ति हा शब्दरत्ने ह्रस्वः अनुपपन्नः इति तस्य तदवयवस्य च निषेधः अत्र यत्र नेयङ् वङ् स्थानावस्त्रि इत्यत्र यङ् वङ् इत्याभ्यां शब्दाभ्याम् अङ्गस्य आक्षेपः एवञ्च यत्र अङ्गघटक उकारे अथवा अङ्गघटक भ्रूशब्दावयव ईकारोकारे यङः स्थितिः दृष्टा तस्यैव अन्यत्र अन्यस्यां विभक्तौ परतः नदीसंज्ञायाः निषेधः यस्य च निषेधः इत्युक्ते प्राप्तौ सत्यामेव निषेधः तदा तस्य नदीत्वं प्राप्तमस्ति
यादृशस्थले यङः एकस्मिन् प्रयोगे उकारस्य स्थाने वङादेशः कृतः वङादेशः कृतः अपरस्मिन् प्रयोगे नदीसंज्ञायाः प्राप्तिः वर्तते ताम प्राप्ताम एव नदीसंज्ञां बाधयितुं ने यङ् वङ् स्थानावस्त्री इति सूत्रस्य प्रवृत्तिः एवं खलु यत्र प्रसक्तिः वर्तते तस्येव निषेधः प्रसक्तम् एव निषिध्यते न अप्रसक्तम् यत्र प्रसक्तिः न वर्तते तत्र निषेधः न सार्थकः एवञ्च नेयङ् वङ् स्थानावस्त्री इति सूत्रेण कुत्र निषेधः यदा नदीत्वस्य प्रसक्तिः वर्तते तत्रैव निषेधः नदीत्वस्य कुत्र प्रसक्तिः यत्र यङादेशः कस्मिंश्चित् एकस्मिन् प्रयोगे दृष्टः तत्रैव नदीत्वस्य प्रसक्तिः तथा तत्र सुभ्रूशब्दे न वर्तते अतः अत्र नदीत्वस्य प्रसक्त्या प्रसक्ति न वर्तते तस्मात् नदीसंज्ञा प्रयुक्त ह्रस्वादेशः भवितुं न अर्हति अयम् अर्थः पूर्वं मया उपपादितः खलु अस्तु कुत्र सर्वत्र भवति इत्युक्ते अत्र सुभ्रूशब्देन भवति खलु कुतः कुत्र भवति चेत् ह्रस्वः स्यात् खलु ह्रस्वः अनुपपन्नः कथं भवेत् यदि नदी संज्ञा स्यात् तर्हि अम्बार्थ नद्योर् ह्रस्वः इति सूत्रेण ह्रस्वः स्यादेव खलु तर्हि ह्रस्वस्य अनुपपत्तिः न वर्तते नदी संज्ञा न भवति इति कृत्वैव अत्र ह्रस्वः अनुपपन्नः नदी संज्ञा विधायकं सूत्रं किं वर्तते युस्त्र्याख्यौ नदी तर्हि नित्य स्त्रीलिङ्गवाचिनौ यौ युदूतौ तौ नदी संज्ञौ स्तः अत्र भ्रूशब्दघटक भ्रूशब्दः नित्य स्त्रीलिङ्गवाचकः न वर्तते भ्रूशब्दः यदा विशेषणं विशेषणवाचकं किमपि पदं भवति तस्य विशेषणवाचकपदस्य नित्यलिङ्गवाचकत्वं न वर्तते न भवति अर्थात् इदं विशेषणवाचकपदम् इदमेव लिङ्गं वक्ति इति निर्णयः कर्तुं न शक्यते आदौ एव उक्तं खलु सीता इति विशेष्यबोधकं पदं वर्तते शुभ्रू इति विशेषं बोधकं पदं वर्तते तर्हि शुभ्रू इत्युक्ते सुष्ठु भ्रूः यस्याः अस्ति इति खलु यदा अन्यपदार्थः पुमान् विवक्षितश्चेत् तदा तर्हि नित्य स्त्रीलिङ्गवाचित्वं वर्तते तर्हि नदीसंज्ञायाः प्राप्ति नास्ति चेत् नदीत्वप्रयुक्त ह्रस्वः ह्रस्वादेशः कुतः भवेत् अवगतवान् अस्तु नदीसंज्ञायाः निषेधः सत्यं नदीसंज्ञायाः निषेधः कर्तुं शक्यते नदीसंज्ञायाः निषेधः अस्ति चेत् नदीत्वाभावप्रयुक्तः ह्रस्वादेशः प्राप्तः नदीत्वप्रयुक्तः ह्रस्वादेशः अत्र प्राप्तः न प्राप्तः तर्हि कथञ्चित् सुभ्रूशब्दस्य नदीत्वं नास्ति इति वक्तव्यं नदीत्वं नास्ति इति इत्युच्यमाने नदीत्वस्य प्रसक्तिः न वर्तते कुतः न प्रसक्तिः तर्हि विशेषणवाचकशब्दे नित्यलिङ्गवाचकत्वं न भवति विशेषणवाचकशब्दे किमपि एवं किमपि विशेषणवाचकं पदं न वर्तते यत् एकं लिङ्गं ब्रूया अत एव प्रथमा विभक्ति विधानकारे सिद्धान्तकौमुद्यां विशेषणवाचकपदस्य यस्य लिङ्गपरिवर्तनं भवति तत्र प्रातिपदिकार्थमात्रेण प्रथमा अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे इत्यस्य उदाहरणम् अलिङ्गाः नियतलिङ्गाश्च प्रातिपदिकार्थमात्रे प्रथमा इत्यस्य उदाहरणम्
अन्यत लिंगास्तु लिंग मात्राधिक्य इत्यस्य तरी अन्यत लिंगाः केचन तटादि शब्दाः विशेषण शब्दाश्च विशेषण शब्दस्य अपि लिंगं नियतं न भवति खलु तर्हि अत्र सुभ्रु इति विशेषण बोधकं पदं वर्तते तस्य लिंगं नियतं नास्ति अतः नित्य स्त्रीलिंग वाचकत्वाभावेन कथम अत्र नदी संज्ञायाः प्राप्तिः अथवा कथञ्चित् नदीत्वं प्राप्तं चेदपि अत्र नेयं वं स्थानावस्त्रीति सूत्रेण तस्य निषेधः भविष्यति उभयथापि नदी नदीत्वं न प्राप्तं वर्तते अतः नदीत्व प्रयुक्त हरस्वादेशः न प्राप्तः कथञ्चित् अस्ति खलु इदानीं कथञ्चित् इत्यनेन मूले आसीत् खलु कथञ्चित् अन्ये तु सामान्ये नपुंसकम् इति कथञ्चित् समादधुः अर्थात् वस्तुतः अत्र नपुंसकत्व विवक्षा कर्तुं न शक्यते कथञ्चित् इत्युक्ते विशेष्यस्य यदा विमर्शः न क्रियते तदा अत्र नपुंसकत्व विवक्षा कर्तुं शक्यते अतः ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण अत्र ह्रस्वादेशः भविष्यति इति उच्यते तदपि न यतोहि कथञ्चिदपि नपुंसकत्व विवक्षा कर्तुं न शक्यते सीता विरहिणः रामस्य इदं वाक्यं वर्तते तेन सीतायाः विशेष्यतया बोधः भवत्येव यदि स्त्रीत्व विशिष्टः अर्थः विशेष्यतया बुद्धश्चेत् इदानीं नपुंसकत्वं कथं विवक्षयितुं शक्यते नपुंसकत्वस्य विवक्षा कर्तुं न शक्यते तस्मात् अत्र सामान्ये नपुंसकं विवक्ष्य ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वादेशः कर्तुं न शक्यते अनेन सीताविरहिणो रामस्य वाक्ये सीतायाः एव विवक्षितत्वेन इदमपि अप्रयोजकमिति सूचितं इदमपि अप्रयोजकम् अर्थात् नपुंसकत्वं सामान्ये नपुंसकत्वं विवक्ष्य ह्रस्व नपुंसके प्रातिपदिकस्य इति सूत्रेण ह्रस्वादेशेन अस्य प्रयोगस्य साधुत्वं प्रयोजकम् इति इदमपि प्रयोजकं न भवितुम् अर्हति इदानीं ने यंग वंग स्थानावस्त्री इति सूत्रं वर्तते खलु अनेन सूत्रेण नदी संज्ञा निषिध्यते तर्हि इदं सूत्रं नय घटितम् अस्ति न वा अतः नय घटितम् अनित्यम् इति परिभाषा वर्तते नय घटितम् अनित्यम् तर्हि नेयंग वंग स्थानावस्त्री इति सूत्रेण विधीयमानः नदी संज्ञा निषेधः अनित्यः एवञ्च सुभ्रु शब्दस्य नदी संज्ञायाः निषेधः न भविष्यति न भविष्यति चेत् नदीत्वं वर्तते वर्तते चेत् नदी संज्ञा प्रयुक्त एव ह्रस्वादेशः अत्र भविष्यति यदि उच्यते तदपि वक्तुं न शक्यते कुतः नय घटितम् अनित्यम् एतादृशं वाक्यं महाभाष्ये न दृष्टम् अतः एतादृशवाक्यस्य भाष्यादौ दृष्टत्वाभावेन अप्रामाणिकत्वात् अप्रामाणिकं वचनमादाय इदानीम् अस्य प्रयोगस्य साधुत्वं वक्तुं न शक्यते न षट् स्वस्रादिभ्यः स्त्रियां यत् प्राप्तं तन्न अर्थात् अत्र षड् संज्ञकात् स्वस्रादिभ्यश्च नीप्तापौ न स्तः इति सिद्धान्तकौमुद्याम् अर्थः स्त्रियां यत् प्राप्तं तन्न तर्हि स्त्रीत्वविवक्षायां क्वचित् नीप्रत्ययः प्राप्तः क्वचित् टाप् प्रत्ययः प्राप्तः यदा ऋकारान्तः वर्तते चेत् ऋण्यभ्यो ङीप् इति सूत्रेण ङीप् प्रत्ययः प्राप्तः यदि क्वचित् टाप् प्रत्ययः प्राप्तः टावृचि इत्यनेन टाप् प्रत्ययः प्राप्तः तर्हि षट् संज्ञकस्वस्रादिभ्यः परौ ङीप् टापौ न स्तः इति सूत्रस्य अर्थः अत्र यथा अनन्तर अव्यवहित ङीप् अनेन सूत्रेण निषिध्यते तद्वदेव टापपि निषिध्यते इति अर्थः अत्र अष्टाध्यायी कस्य कंठस्थे वर्तते
तरी न षट सुस्रादिभ्यः इति सूत्रं वर्तते। तस्मात् सूत्रात् अव्यवहित उत्तरं सूत्रं किम् अस्ति? अग्रे तरी अष्टाध्याय्याम् अनन्तरस्य विधिर्भवति प्रतिषेधो वा अनन्तरम् अजाद्यतष्टाप् इति सूत्रं वर्तते न षट्सस्रादिभ्यः। अत्र अनन्तरस्य विधिर्भवति प्रतिषेधो वा, तर्हि न षट्सस्रादिभ्यः इत्यनेन निषेधः कर्तव्यः। तर्हि कस्य? अनन्तरस्य। तर्हि एवं वक्तव्यं, यथा अनन्तरष्टाप् भवति तथा व्यवहित नीप् अपि अनेन निषिध्यते अष्टाध्यायी क्रमानुरोधेन। अष्टाध्यायी क्रमानुरोधेन व्यवहितः टाप् वर्तते ङीप् वा न? व्यवहितः वर्तते ङीप्। ङीप् अत्र कथं मनोरमायाम् अस्ति? अनन्तर ङीप् इव व्यवहित टाप् अपि निषिध्यते। अयमेव पाठः अस्ति खलु? अत्र पठन्तु, अत्र अयप् मध्ये एकवारं दृष्ट्वा सूचयन्तु। न षट् सुस्रादिभ्यः, न ततः पूर्वं न षट् सुस्रादिभ्यः अजाद्यतश् एकेन वक्तव्यं। हा वदन्तु। हा पूर्वं पूर्वं तर्हि अनन्तरः कः अस्ति? अनन्तरः इत्युक्ते अत्यन्तसमीपवर्ती। हा व्यवहितः वर्तते अजाद्यतष्टा। तर्हि यदि व्यवहिताव्यवहितत्वं द्रष्टव्यं चेत् नीपि वर्तते टापि वा? अव्यवहितत्वं कुत्र अस्ति? नीपि। हा नीपि, हा न टापि अस्ति खलु? टाब्रिचि न षट् स्वस्त्रादिभ्यः। टाब्रिचि इति सूत्रानन्तरं किम् अस्ति भवान् वदतु? पुस्तकमस्ति खलु? हा न तर्हि टाब्रिचि न षट् स्वस्त्रादिभ्यः न टाब्रिचि न स अत्र अस्ति न षट् स्वस्त्रादिभ्यः। अत्र टाब्रिचि न षट् स्वस्त्रादिभ्यः इति सूत्रयोर्मध्ये कति सूत्राणि वर्तन्ते? अव्यवहित वर्तते टाब्रिचि, तर्हि अत्र टाप्रिचि अस्ति खलु? तर्हि टापि एव अव्यवहितत्वं आगतं खलु? न सत्यं, किन्तु टापि इदानीम् अव्यवहितत्वम् अस्ति न वा? तर्हि यथा पूर्वं प्रश्नः अवगन्तव्यः, तदनन्तरम् अहं यथा कथञ्चित् समाधानं वदामि। अत्र न षट् स्वस्त्रादिभ्यः इति सूत्रं वर्तते खलु, तस्य सूत्रस्य अव्यवहितसम्बन्धः, अव्यवहितसामीप्यसम्बन्धः केन सूत्रेण साकं वर्तते? टाब्रिचि इति सूत्रेण साकमस्ति अथवा रिण्यभ्यो ङीप् इति सूत्रेण साकं वर्तते? हा टाब्रिचि इति सूत्रेण साकं। तर्हि यथा अनन्तर टाप् निषिध्यते तथा व्यवहित ङीप् निषिध्यते इति वक्तव्यमासीत्, किन्तु तथा अनुक्त्वा अव्यवहित ङीप् यथा निषिध्यते तद्वत् व्यवहित टाप् इति निषिध्यते इत्युक्तं खलु। तर्हि कुतः? तर्हि अत्र उच्यते
नीपः अपि अस्ति किन्तु ता न षट्षस्त्रादिभ्यः इत्यस्मात् सूत्रात् अव्यवहित पूर्वं ता वृत्ति वर्तते खलु तदनन्तरं एवं तर्हि इदानीं नीपि अपि अव्यवहितोत्तरत्वं वर्तते तापि अपि अस्ति ता वृत्ति इति सूत्र सत्यं किन्तु ता वृत्ति इति सूत्रे विशिष्यतया तापः उपादानम् अस्ति न वा ता वृचि इति सूत्रे तापः उपादानम् अस्ति न वा अस्ति चेत् इदानीं तापि अपि अव्यवहितोत्तरत्वं सम्भवति खलु यथा ङीपि वर्तते तदवत् तापि अपि अत्र ग्रन्थः कथम् अस्ति यथा अव्यवहित ङीप् बाध्यते तदवत् व्यवहित ताप अपि बाध्यते तर्हि व्यवहित टाप अव्यवहित ङीप् इत्यस्य अर्थः अजाद्यतष्टाप मुख्यतया टाप प्रत्यय विधायकम् इदमेव सूत्रम् अजाद्यतष्टाप तस्मिन् टापि न षट् सहस्रादिभ्यः इति सूत्रापेक्षया व्यवहितत्वं गृहीतं वर्तते न वा अतः तद्दृष्ट्या इदानीं यथा अव्यवहित ङीप् न षट्स्वस्त्रादिभ्य इति सूत्रेण निषिध्यते तदवत् व्यवहित टाप व्यवहित टाप इत्युक्ते आदौ एव न षट्स्वस्त्रादिभ्य इति सूत्रस्य व्यवहितत्व सम्बन्धः अजाद्यत टाप इति सूत्रेण विधीयमाने टापि गृहीतो वर्तते सम्बन्धः गृहीतश्चेत् इदानीं न षट्स्वस्त्रादिभ्य इति सूत्रापेक्षया व्यवहितत्वं तापि वर्तते अव्यवहितत्वं नास्ति नीपः प्रसंगात् नीपः प्रकरणात् इदानीं प्रकरणेन तु न षट्षस्त्रादिभ्यः इति सूत्रापेक्षया अव्यवहितत्वं नीपि गृहीतम् एवं खलु तर्हि नीपि प्रकरणेन अव्यवहितत्वं गृहीतं वर्तते तापि प्रकरणेनैव व्यवहितत्वं गृहीतं वर्तते तर्हि तापः प्रकरणम् इत्युक्ते टाब्रिचि इति एकस्य सूत्रस्य न अपि तु टापः प्रकरणं कुतः आरभ्यते अजाद्यतष्टाप् इत्यतः टापः प्रकरणम् आरभ्यते तत्र तु न षट्षस्रादिभ्य इत्यस्य व्यवहितत्वसम्बन्धः एव गृहीतः नीपः प्रकरणं कुत्र आरभ्यते ऋण्यभ्यो ङीप् इत्यतः एवञ्च तस्मिन् अजाद्यतष्टाप् इति सूत्रानन्तरमेव ऋण्यभ्यो ङीप् इति सूत्रं वर्तते खलु तर्हि अव्यवहितसम्बन्धः केन गृहीतः प्रकरणात् अव्यवहितसम्बन्धः ङीपि गृहीतः प्रकरणात् व्यवहितसम्बन्धः टापि गृहीतो वर्तते इति धिया भट्टोजिदीक्षितेन अव्यवहित ङीप् यथा बाध्य निषिध्यते तद्वत् व्यवहित टाप् अपि निषिध्यते इत्युक्तम् अवगतम् अनन्तर ङीप् अव्यवहित ङीप् इव अनन्तर व्यवहित टाप् अपि निषिध्यते राह् पुम्बदिति रै शब्दः स्त्रियामपि वर्तते अत एव राह् पुम्बदिति इत्युक्ते स्त्रियां विद्यमानः यः रै शब्दः तस्य स्त्रीलिङ्गे रूपाणि पुम्बद् भविष्यन्ति इत्युक्ते रै शब्दः स्त्रीलिङ्गे अपि वर्तते इत्यर्थः अत्र किं प्रमाणं रै शब्दः स्त्रीलिङ्गे वर्तते तर्हि क्षीरस्वामिनः वाक्यमेव प्रमाणं वर्तते कोशे तथा उक्तमस्ति रै शब्दः स्त्रियाम् इत्येके स्मरणादिति भावः तथा च क्षीरस्वामी रात्येनम् इति राह स्त्रियाम् इत्येके रात्येनम् इति राह स्त्रियाम् इत्येके केचन आचार्याः रै शब्दः स्त्रियामपि वर्तते इति स्वीकुर्वन्ति तथा च केषाञ्चिन्नये रै शब्दस्य स्त्रियामपि वर्तिता वर्तते तेषान्नये पुम्बत् रै शब्दस्य रूपं
भविष्यति। अमर कारेण अपि स्त्रियां नौ तरी तरणी ही तरी ही इति अमर सिंहेनापि उक्तम् इति अजन्ताः स्त्रीलिङ्गाः अथ अजन्त नपुंसक लिंगम अथ इति अथ शब्दः आनन्तर्यार्थकः आनन्तर अनन्तरम् आनन्तर्यार्थ इदानीं अवकाशः अपेक्षते किं दशनिमेषस्य गुरुजी अपेक्षते इदानीं द्वादशवादनं न व्याख्यानमस्ति तर्हि कति वादनपर्यन्तम् अत्र पाठः चालनीयः किञ्चित् पाठय पञ्चनिमेष हा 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 तर्हि अस्तु दीयतां हा हा दीयतां दीयतां।